विद्या नाम नरस्य रूपमधिकं प्रच्छन्नगुप्तं धनम्। विद्या भोगकरी यशस्सुखकरी विद्या गुरूणां गुरुः। विद्या बन्धुजनो विदेशगमने विद्या परं दैवतम्। विद्या राजसु पूज्यते न तु धनं विद्याविहीनः पशुः। विद्यामित्रं प्रवासेषु भार्यामित्रं गृहेषु च। व्याधितस्यौषधं मित्रं धर्मो मित्रं मृतस्य च। रूपयौवनसम्पन्नाः विशालकुलसम्भवाः विद्याहीना न शोभन्ते निर्गन्धा किंशुका इव। पुस्तकस्था तु या विद्या परहस्तगतं धनं कार्यकाले समुत्पन्ने न सा विद्या न तद्धनम्। श्रीगुरुभ्यो नमः।